अथैकोनषष्टितमः सर्गः। मम त्वश्वानि वृत्तस्य न प्रावर्तन्त वर्त्मनि उष्णमश्रुविमुञ्चन्तो रामे सम्प्रस्थिते वनम्। उभाभ्याम् राजपुत्राभ्यामथ कृत्वाहमञ्जलिम् प्रस्थितो रथमास्थाय तद्दुःखमपि धारयन्। गुहेन सार्धम् तत्रैव स्थितोऽस्मि दिवसान् बहून्। आशया यदि माम् रामः पुनः शब्दापयेदिति विषयेते महाराज महाव्यसनकर्षिताः। अपि वृक्षाः परिम्लानाः सपुष्पाङ्कुरकोरकाः उपतप्तोदका नद्यः पल्वलानि सरांसि च परिशुष्कपलाशानि वनान्युपवनानि च न च सर्पन्ति सत्त्वानि व्याला न प्रचरन्ति च। रामशोकाभिभूतम् तन्निष्कूजमभवद्वनम् लीनपुष्करपत्राश्च नद्यश्च कलुषोदकाः सन्तप्तपद्माः पद्मिन्यो लीनमीनविहङ्गमाः। जलजानि च पुष्पाणि माल्यानि स्थलजानि च नातिभान्त्यल्पगन्धीनि फलानि च यथा पुरम्। अत्रोद्यानानि शून्यानि प्रलीनविहगानि च न चाभिरामानारामान् पश्यामि मनुजर्षभा। प्रविशन्तमयोध्यायाम् न कश्चिदभिनन्दति नरा राममपश्यन्तो निःश्वसन्ति मुहुर्मुहुः। देवराजरथम् दृष्ट्वा विना राममिहागतम् दूरादश्रुमुखः सर्वो राजमार्गे गतो जनः। हर्म्यैर्विमानैः प्रासादैरवेक्ष्य रथमागतम् हाहाकारकृता नार्यो रामादर्शनकर्षिताः। आयतैर्विमलैर्नेत्रैरश्रुवेगपरिप्लुतैः अन्योन्यमभिवीक्षन्ते व्यक्तमार्ततरा स्त्रियः। नामित्राणाम् न मित्राणामुदासीनजनस्य च अहमार्ततया कञ्चिद्विशेषम् नोपलक्षये। अप्रहृष्टमनुष्या च दीननागतुरङ्गमा आर्तस्वरपरिम्लाना विनिश्वसितनिस्वना। निरानन्दा महाराज रामप्रव्राजनातुरा कौसल्या पुत्रहीनेव अयोध्या प्रतिभाति मे। सूतस्य वचनम् श्रुत्वा वाचा परमदीनया बाष्पोपहतया सूतमिदम् वचनमब्रवीत्। कैकेय्या विनियुक्तेन पापाभिजनभावया मया न मन्त्रकुशलैर्वृद्धैः सह समर्थितम् न सुहृद्भिर्न चामात्यैर्मन्त्रयित्वा सनैगमैः। मया यमर्थः सम्मोहात् स्त्रीहेतोः सहसा कृतः भवितव्यतया नूनमिदम् वा व्यसनम् महत्। कुलस्यास्य विनाशाय प्राप्तम् सूतयदृच्छया सूतयद्यस्ति ते किञ्चिन्मयापि सुकृतम् कृतम्। त्वम् प्रापयाशु माम् रामम् प्राणाः सन्त्वरयन्ति माम् यद्यद्यापि ममैवाज्ञा निवर्तयतु राघवम्। न शक्ष्यामि विना रामम् मुहूर्तमपि जीवितुम् अथवापि महाबाहुर्गतो दूरम् भविष्यति। मामेव रथमारोप्य शीघ्रम् रामाय दर्शय। वृत्तदंष्ट्रो महेश्वासः क्वासौ लक्ष्मणपूर्वजः यदि जीवामि साध्वेनम् पश्येयम् सीतया सह। लोहिताक्षम् महाबाहुमामुक्तमणिकुण्डलम् रामम् यदि न पश्येयम् गमिष्यामि यमक्षयम्। अतो नु किम् दुःखकरम् योऽहमिक्ष्वाकुनन्दनम् इमामवस्थामापन्नो नेह पश्यामि राघवम्। हा राम रामानुजः हा वै देहि तपस्विनी न माम् जानीत दुःखेन म्रियमाणमनाथवत्। स तेन राजा दुःखेन भृशमर्पितचेतनः अवगाढः सुदुष्पारम् शोकसागरमब्रवीत्। रामशोकमहावेगः सीताविरहपारगः श्वसितोऽर्मि महावर्तो बाष्पवेगजलाविलः। बाहुविक्षेपमीनोऽसौ विक्रन्दितमहास्वनः प्रकीर्णकेशशैवालः कैकेयी बडवामुखः। ममाश्रुवेगप्रभवः कुब्जावाक्यमहाग्रहः वरवेलो नृशंसाय रामप्रव्राजनायतः।
यस्मिन् वदनि मग्नोऽहम् कौसल्ये राघवम् विना दुस्तरो जीवता देवि मयायम् शोकसागरः अशोभनम् योऽहमिहाद्य राघवम् दिदृक्षमाणो न लभे स लक्ष्मणम् इतीव राजा विलपन् महायशाः पपाततूर्णम् शयने समूर्च्छितः इति विलपति पार्थिवे प्रणष्टे करुणतरम् द्विगुणम् च रामहेतोः वचनमनुनिशम्य तस्य देवी भयमगमत् पुनरेव राममाता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 59तमः सर्गः।